नमस्कार मित्राणि शुभसन्ध्या। बहुदिनात् परं पुनश्च वयम् एकवारम् अत्र सम्मिलितः। अद्यतन अस्माकं यः चर्चायाः विषयः अस्ति स च वर्तते उपनिषदः इति। परीक्षा यद्यपि अत्यन्तनिकटे अस्ति, अत्यन्तसमीपे एव अस्ति, दशमदिनाङ्के परीक्षा अस्ति। ततः 8 दिवसात् पूर्वमेव वयम् उपनिषदः इति विषयमेव आलोचनां कुर्मः। पुनश्च परीक्षापर्यन्तं वयं प्रत्यहं पूर्वपठितविषयान् अपि एकवारमपि स्मरणं कुर्मः, सामान्यज्ञानविषये अपि चर्चां कुर्मः। ये खलु जगन्नाथविश्वविद्यालयस्य शिक्षाशास्त्रीपरीक्षां दत्तवन्तः तेषां तु बहु सम्यक् आसीत्। अतः प्रायः शिक्षणाभिरुचिप्रश्नाः अपि अस्माकं वीडियोतः एव सर्वे प्रश्नाः आसन्। तदपि बहु जनाः उक्तवन्तः एव। अस्तु, यत्किमपि भवतु, अद्य वयम् उपनिषद इति विषये एव चर्चां कुर्मः। उपनिषद इत्यस्य संक्षिप्तं परिचयं प्राप्नुमः, पुनश्च परीक्षोपयोगी केचन प्रश्नाः सन्ति, तेषां विषये अपि चर्चां कुर्मः एव। उपनिषद इति किम् अस्ति इति एकवारम् अवगच्छन्तु एव। संस्कृतसाहित्ये इतिहासं यदि वयम् एकवारं पश्यामः, तत्र प्रारम्भिकसमये आगच्छति चत्वारः वेदाः इति। तत्र चत्वारः वेदेषु अत्यन्तप्राचीनतमः वेदः भवति ऋग्वेदः। वेदानाम् अनन्तरम् आगच्छति उपनिषदः इति। अतः वक्तुं शक्नुमः एव वेदानां सारम् एव अस्ति उपनिषदः इति। खलु अस्माकं चत्वारः वेदाः सन्ति, चतुर्णां वेदानां सारः कः भवति? उपनिषदः इति। पश्यामः चेत् सर्व उपनिषदानां मध्ये सारम् 800 कति उपनिषदः सन्ति इति इदानीं पर्यन्तं न निश्चितं। जनानां भिन्नं भिन्नं मतं भवति, किन्तु सम्पूर्णं यदि मुख्यरूपेण पश्यामः चेत् साररूपेण इदानीं 800 इत्युक्ते 108 उपनिषदाः मुख्यरूपेण सन्ति इति विद्वान् जनाः वदन्ति एव, विद्वन्तः वदन्ति। तेषु ये खलु 800 उपनिषदः सन्ति, तेषु 10 उपनिषदः ऋग्वेदसम्बन्धीयाः, 9 उपनिषदः शुक्लयजुर्वेदसम्बन्धीयाः, 32 उपनिषदः कृष्णयजुर्वेदसम्बन्धीयाः, 16 उपनिषदः सामवेदसम्बन्धः, अन्ते एव 31 उपनिषदः अथर्ववेदसन्दर्भः। भिन्नं भिन्नं मतं भवति एव, भवन्तः तु जानन्ति एव। 100 उपनिषदानां संख्या इति प्रसिद्धं भवति, किन्तु तथापि तेषु 100 उपनिषदेषु अपि साम्प्रतिकसमये कति उपनिषदः उपलब्धाः सन्ति, जनमानसेषु अपि वर्तन्ते, ते च भवन्ति 10 उपनिषदः। 10 उपनिषदः एव इदानीन्तनसमाजे सम्पूर्णरूपेण जनानां समीपे अपि भवति। एकवारं वदामि एव। ईशोपनिषद, केनोपनिषद, कठोपनिषद, प्रश्नोपनिषद, मुण्डकोपनिषद, माण्डुक्योपनिषद, तैत्तिरीयोपनिषद, छान्दोग्य, बृहद् आरण्यकोपनिषद, श्वेताश्वत उपनिषद, एवं प्रकारेण ऐत्तिरीय उपनिषद, एवं प्रकारेण 10 उपनिषदाः प्रसिद्धाः सन्ति एव। यदि अहं वदामि चेत् इतः अहम् उपनिषद्द्वयम् एव पठितवान्। एकमस्ति कठोपनिषद, पुनः अस्ति एव ऐत्तिरीय उपनिषद। तैत्तिरीय उपनिषद, क्षम्यताम्। उपनिषद्द्वयम् अहं सम्पूर्णरूपेण पठितवान्। तैत्तिरीय उपनिषदः तु तथा अवगमनं न अभवत्, किन्तु कठोपनिषदं सम्पूर्णरूपेण पठितवान्। अत्यन्तम् आनन्दम् अपि प्राप्तवान् एव। यम नचिकेता विषये एव वर्णितः अस्ति। उपनिषदः अपि नाम तत्र यत् भवति खलु गीताप्रेस् इत्यस्य आपणः भवति, तत्र समुचितमूल्येन प्राप्तं भवति। भवन्तः गत्वा ततः स्वीकर्तुम् अर्हन्ति एव। अग्रे पश्यामः। एतावत् ज्ञातवन्तः एव। 800 इत्युक्ते 8+1 उपनिषदाः सन्ति। तेषु 10 उपनिषदाः प्रसिद्धाः एव भवन्ति एव। अग्रे पश्यामः। इदानीं पश्यन्तु, वेदः पुनश्च तेन वेदेन सह कः उपनिषदः सम्बन्धितः अस्ति इति। प्रारम्भिकसमये पश्यन्तु, ऋग्वेदः इति अस्ति। अस्माकं सर्वप्राचीनतमः वेदः भवति ऋग्वेदः। वेदानां विषये अपि चर्चा अस्माकं प्रायः जाता एव। यदि सम्भवति चेत् एतेषां विषये केवलम् अभ्याससत्रमेव अग्रे चालयामः एव। प्रारम्भिकसमये अस्ति ऋग्वेदः। ऋग्वेदविषये पश्यन्ति चेत् ऋग्वेदस्य उपनिषद्द्वयं तत्र संश्लिष्टः भवति। एकं भवति ऐत्तिरीय उपनिषद, अपरम् एकं भवति साङ्ख्ययन उपनिषदः इति अस्ति। कौशितिक उपनिषदः अपि वदन्ति एव। ऋग्वेदेन सह संश्लिष्टः वेदः भवति साङ्ख्ययन ऐत्तिरीय इति। परवर्ती समये अस्ति शुक्लयजुर्वेदं तु जानन्ति एव। यजुर्वेदस्य भागद्वयं भवति। एकं भवति शुक्लयजुर्वेदः, परम् एकं भवति कृष्णयजुर्वेदः इति। शुक्लयजुर्वेदस्य उपनिषदः भवति ईशोपनिषदः, पुनश्च बृहदारण्यकोपनिषदः इति।
सर्वपुरातनोपनिषद् भवति एव, अवगच्छन्तु एव, प्रथमम् उपनिषद् इति वक्तुं शक्नुमः एव। बहु पुरातनं भवति एव। शुक्लयजुर्वेदेन सह सम्बन्धित उपनिषद्द्वयम्, एकम् अस्ति ईशोपनिषद, अपरमेकमस्ति बृहदारण्यकोपनिषद् इति। पुनः अस्ति कृष्णयजुर्वेदः इति। कृष्णयजुर्वेदे अपि तैत्तिरीयोपनिषदः, कठोपनिषदः, श्वेताश्वत उपनिषदः, मैत्रायणी उपनिषदः, महानारायण उपनिषदः। एतेषु अहं कठोपनिषदं सम्पूर्णं पठितवान् एव, यत्र यम नचिकेता एतयोः संवादः भवति। अधिकं तत्रैव तस्मिन् विषये न चर्चयामि, यतोहि कश्चन तस्य विषये चर्चयामः चेत् कदाचित् अधिककालः अपि गन्तुम् अर्हति एव। सामान्यरूपेण उपनिषदः अपि भवन्तः तत्र आपणात् प्राप्य अपि पठितुम् अर्हन्ति। ऋग्वेदस्य उपनिषद्द्वयम् ऐतरेय उपनिषदः, साङ्ख्यायन उपनिषदः। शुक्लयजुर्वेदस्य तद्वदेव ईशोपनिषदः, बृहदारण्यकोपनिषदः। बृहदारण्यकोपनिषदः बहु पुरातनोपनिषदः अपि भवति। तद्वदेव कृष्णयजुर्वेदस्य विषये चर्चां कुर्मः चेत् कृष्णयजुर्वेदे अपि तथैव तैत्तिरीयोपनिषदः, पुनश्च कठोपनिषदः, श्वेताश्वेत उपनिषदः, मैत्रायणी उपनिषदः, महानारायण उपनिषदः, एवं प्रकारेण उपनिषदः एव सन्ति एव। अत्र मुख्यरूपेण यम नचिकेता एतयोः संवादः एव अत्र भवति। सारांशं सामान्यरूपेण कठोपनिषद्विषये वदामि, यतोहि एतत् सम्पूर्णम् अहम् अधीतवान् उपनिषदं। तत्र प्रारम्भिकसमये किं भवति, बाजस्रव इति एकः ऋषिः भवति, मुनिः भवति, सः यज्ञं करोति। यज्ञं यदा करोति तदा सः यज्ञे किं करोति, दानसमये सः ब्राह्मणानां कृते ऋग्गुण, वृद्ध, धेनुप्रदानं करोति। एतत् सर्वं तस्य पुत्रः नचिकेता एव पश्यति। नचिकेता एव दृष्ट्वा एव स्वपितरं गत्वा वदति एव, पिता किमर्थं समुचितधेनुं स्वसमीपे संस्थाप्य ऋग्गुण, वृद्ध धेनूनां प्रदानं करोति। तस्मिन् समये बाजस्रवः किमपि न प्रत्युत्तरति। अतः अनन्तरं नचिकेता स्वयं गच्छति, वारं पृच्छति, पिता सर्वं तु भवान् दानं करोति, किन्तु मह्यं कस्मै भवान् प्रदानम् अकरोत्, मां कस्मै प्रदानम् अकरोत्। तस्मिन् समये एवं यदा वारत्रयं प्रश्नं करोति तदा एव बाजस्रव ऋषिः अत्यन्तं क्रोधितः भवति। अनन्तरमेव वदति, अहं भवतः दानं यमाय कृतवान्, भवान् इदानीं यमाय कृतवान् इति वदति क्रोधेन। तदा सः एव अत्यन्तं दुःखितः भवति। अनन्तरं सिद्धतां कृत्वा यमस्य निकटे गच्छति। तत्रापि यमद्वारस्य बहिः एव सः दिनत्रयं, प्रायः कालत्रयं तिष्ठति। अनन्तरं यमः आगच्छति, यम नचिकेता एतयोः संवादः भवति। तदेव अस्ति कठोपनिषदः इति। अस्तु, अग्रे पश्यामः। सामवेदे यदि पश्यामः, छान्दोग्योपनिषदः केनोपनिषदः सम्बन्धितः भवति। परवर्ती समये पश्यन्ति चेत् अथर्ववेदस्य विषये चर्चां कुर्मः चेत् अथर्ववेदे प्रश्नोपनिषदः, पुनश्च मुण्डकोपनिषदः, माण्डूक्योपनिषदः, एवं प्रकारेण उपनिषत्त्रयमपि तत्रापि वर्तते एव। अतः एते एव दश मुख्याः ये खलु आसन् अस्माकम् उपनिषदः। ते कैः वेदैः सह सम्बन्धिताः सन्ति, केन वेदेन सह सम्बन्धिताः सन्ति, तेषां विषये एव वयं चर्चितवन्तः एव। इदानीं प्रश्नोत्तराणां विषये सम्पर्के चर्चयामः एव। सामान्यरूपेण ज्ञातवन्तः एव, उपनिषदं भवति एव वेदानां सारः। उपनिषदानां सारः भवति वेदान्तः इति, एतदपि अवगच्छन्तु एव। अग्रे अपि चर्चां कुर्मः एव। प्रारम्भिकप्रश्नः अस्ति, उपनिषद् इति पदे कः प्रत्ययः अस्ति? चत्वारः अत्र प्रश्नाः सन्ति एव। उपनिषदः इति पदे कः प्रत्ययः अस्ति? उपनिषद् पदे के सन्ति एकवारम् अवगच्छन्तु, एतद् महत्त्वपूर्णं भवति। उपनिषद् इति पदे के सन्ति? अत्र प्रारम्भिकसमये उप इति अस्ति, तदनु नीस्, क्षम्यतां, सम्यक् लेखने अत्र व्यवस्था न भवति। तदुपरान्त नीस् इति अस्ति, उपसर्ग, नीस् तदुपरान्त अस्ति, पुनश्च निषद् इति भवति, क्षम्यतां, निषद् इति अस्ति, अनन्तरं निषद्, अनन्तरम् अत्र कः प्रत्ययः अस्ति इति अत्र प्रश्नम् अस्ति एव। परवर्ती समये निषद्, तदुपरान्त कः प्रत्ययः? पश्यामः चेत् अत्र प्रत्ययः भवति क्विप् प्रत्ययः, क्विप् अत्र प्रत्ययः आगच्छति, क्विप् प्रत्ययः। अनेकाः अपि वदन्ति ता इति, अत्र प्रत्ययः अस्ति क्विप् प्रत्ययः। अग्रे परवर्ती प्रश्नं प्रति गच्छामः। ब्रह्मविद्या वर्तते, ब्रह्मविद्या एतेषु किम् अस्ति?
संहिता, ब्राह्मणः, आरण्यक, उपनिषदः इति। एतेषु चतुर्षु ब्रह्मविद्या कः भवति इति प्रश्नं करोति एव। अत्र पश्यामः चेत् समीचीनम् उत्तरम् अत्र भवति, एतेषु ब्रह्मविद्या भवति उपनिषदः इति। उपनिषदः भवति ब्रह्मविद्या। तत्र ब्रह्मविद्या इति शब्दं भवन्तः गीतासु श्रोतुं पारयन्ति एव। ब्रह्मविद्यायां योगशास्त्रे कृष्ण-अर्जुन-संवादे एवं प्रकारेण अत्र ब्रह्मविद्या किमस्ति, उपनिषदेव भवति एव। तत्रापि ब्रह्मविद्या इत्युक्ते उपनिषदस्य उपनिषद इति अपि तत्रापि बोधयति एव। परवर्ती प्रश्नं प्रति गच्छामः। भवन्तः उत्तराणि अपि तत्र कामेण्ट् बाक्स् मध्ये निश्चयेन लिखन्तु। वेदान्तो नाम डैश् वर्तते, वेदान्त नाम किम् अस्ति इति जानन्ति एव। वेदान्त अत्र अस्माकं ये खलु दर्शनशास्त्रसम्बन्धी एव अस्ति एव। वेदान्त नाम किम् अस्ति इति प्रश्नं करोति। सामान्यरूपेण वेदान्त इति शब्दः आगच्छति, अतः किञ्चित् वेदान्तविषये वदामि एव। यत् खलु अस्माकं दर्शनशास्त्रमस्ति, दर्शनशास्त्रं द्विविधं भवति। एकम् अस्ति आस्तिकम्, अन्यम् एकं भवति नास्तिकम्। आस्तिकदर्शनानां संख्या अस्ति षड्, नास्तिकदर्शनानामपि संख्या भवति त्रीणि। कस्युचित् स्थानेषु षड् इति अपि लिखितं भवति। अस्तु, परित्यजन्तु एव। षड्सु दर्शनेषु एकम् आगच्छति साङ्ख्य, योग, पुनश्च न्याय, मीमांसा। साङ्ख्य, योग, न्याय, मीमांसा, पुनश्च वेदान्त। अवशिष्टं भवति साङ्ख्य, योग, मीमांसा, वेदान्त। ते च साङ्ख्य, योग, पुनः वैशेषिक, न्याय, मीमांसा, वेदान्त। एवं प्रकारेण षड्दर्शनानि सन्ति आस्तिक। तदनु एव नास्तिक अपि त्रीणि सन्ति, चार्वाक, जैन, बौद्ध। एवं प्रकारेण त्रीणि दर्शनानि सन्ति। अस्तु, परित्यजामः एतत् सर्वं। वेदान्तो नाम किम् इत्यत्र प्रश्नमस्ति एव। अनुमानप्रमाणम्, आप्तोपदेशः, उपासनादिकम् अथवा उपनिषदप्रमाणं। पश्यामः चेत् वेदान्तो नाम उपनिषदप्रमाणम् इति वाक्यमेव प्रसिद्धं भवति। सम्यक् उत्तरमपि अत्र भवति, वेदान्त नाम उपनिषदप्रमाणम् इति। परवर्ती प्रश्नं प्रति गच्छामः, चतुर्थप्रश्नं प्रति। एतस्य विषये अपि अहं पूर्वमपि चर्चितवान् एव। उपनिषदा संख्यां वर्तते, संख्या इति संख्यां वर्तते, संख्यां वर्तते। एकोत्तर एकशतम्, अष्टादशोत्तर एकशतम्, अष्टोत्तर एकशतम्, एकविंशति उत्तर एकशतम् इति। उत्तर इत्युक्ते अधिकं भवति। उपनिषदानां संख्या का अस्ति इति तत्र प्रश्नं करोति एव। उपनिषदसंख्या का अस्ति? 101, 118, 108 अथवा 121। एतस्य सन्दर्भे अहं पूर्वमेव नाम संशयस्य समाधानं कृतवान् आसम्। उपनिषदानां संख्या अस्ति अष्टोत्तर एकशतम् इति। तत्रापि पुनः ध्यानं दातव्यं, साम्प्रतिकसमये प्रसिद्धोपनिषदानां संख्या का इति प्रश्नं करोति चेत् 10 इति लिखन्तु। उपनिषदानां संख्या का इति प्रश्नं भवति चेत् अष्टोत्तर एकशतम् इति भवन्तः वक्तुम् अर्हन्ति एव। किन्तु प्रसिद्ध उपनिषदानां संख्या पुनश्च इदानीन्तन समाजे उपलब्धानां उपनिषदानां संख्या का इति प्रश्नम् आगच्छति चेत् तत्र भवन्तः 10 इति वक्तुं शक्नुवन्ति एव। अग्रे परवर्ती प्रश्नं प्रति गच्छामः। सर्वप्राचीनोपनिषद् अस्ति, तत्र द्रष्टुम् अर्हन्ति एव। अत्र एतेषु चतुर्षु उपनिषदेषु, एतेषु उपनिषदेषु, 10 उपनिषदेषु सर्वप्राचीनोपनिषदं किमस्ति इत्यत्र प्रश्नं करोति एव। बृहदारण्यकोपनिषदः, मुण्डकोपनिषदः, ईशावास्योपनिषदः, कठोपनिषदः एव। एवं प्रकारेण 4 विकल्पाः सन्ति एव। भवन्तः अत्र समीचीनम् उत्तरं किं भवति वक्तुम् अर्हन्ति एव। एतेषु चतुर्षु उपनिषदेषु सर्वप्राचीनतम उपनिषदं किं वर्तते इति अत्र भवन्तः उत्तराणि वक्तुमपि अर्हन्ति एव। अत्र पश्यामः चेत् समीचीनम् उत्तरं भवति एव, ईशोपनिषद इति। ईशावास्योपनिषदः, क्षम्यताम्, ईशावास्योपनिषदः एव सर्वपुरातनोपनिषदं भवति एव। ये खलु शुक्लयजुर्वेदसम्बन्धी अस्ति ईशावास्योपनिषदः, केन सह सम्बन्धितः इति प्रश्नमपि कदाचित् भवितुम् अर्हति एव। ईशावास्योपनिषदः शुक्लयजुर्वेदेन सह एव सम्बन्धितः भवति एव। तद्वदेव कदाचित् प्रश्नः एवमपि भवितुम् अर्हति एव। लिखामि किञ्चित् सामान्यरूपेण। एतावत् यथेष्टं भवति। शुक्लयजुर्वेद इति भवन्तः ज्ञास्यन्ति एव। तद्वदेव अन्यमेकमस्ति बृहदारण्यकोपनिषद्। एतदपि केन सह सम्बन्धितः भवति? तद्वदेव शुक्लयजुर्वेदः इति। क्षम्यताम्, केन सह सम्बन्धितः इत्युक्ते शुक्लयजुर्वेदः। शुक्लयजुर्वेदेन सह एव एतदपि संश्लिष्टः भवति। पुनश्च मुण्डकोपनिषद, कठोपनिषद, एतद् द्वयमपि स्मरणे स्थापयन्तु। कठोपनिषदः भवति कृष्णयजुर्वेदः,
पुनश्च मुण्डुकमाण्डुक्ये एतद् उपनिषद्द्वयं भवति अथर्ववेदेन सह अथर्ववेदेन सह एतत् सर्वं योजिता भवन्ति। यजुर्वेदस्य उपनिषदत्रयं बृहदारण्यक ईशावास कठोपनिषद एतत्त्रयं यजुर्वेदस्य भवति। मुण्डक उपनिषदेव अथर्ववेदेन सह सम्बन्धितः भवति एव। अस्तु, अत्र सम्यक् उत्तरं भवति। सर्वप्राचीन उपनिषद किम् अस्ति? शुक्लयजुर्वेदस्य ईशावास्य उपनिषदेव भवति। परवर्ती प्रश्नः अस्ति, एतादृशानि वाक्यानि तु सर्वदा स्मरणे स्थापनीयमेव। असतो मा सद्गमय वाक्यमस्ति, असतो मा सद्गमय। एतद् वाक्यम् अथवा एतद् उक्ति, एषा उक्ति, एतदुक्ति न भवति एव, एषा उक्ति कस्याम् उपनिषदि वर्तते? प्रश्नमत्र अस्ति, असतो मा सद्गमय एतद् उक्ति अथवा एषा उक्ति कस्याम् उपनिषदि वर्तते इत्यत्र प्रश्नमस्ति एव। बृहदारण्यक उपनिषद, पुनश्च तदुपरान्तः अस्ति मुण्डुक उपनिषदि, ईशावास्य उपनिषदि, कठोपनिषदि। एवं प्रकारेण चत्वारि विकल्पाः सन्ति। अत्र प्रश्नं करोति, असतो मा सद्गमय एतद् वाक्यम् अथवा एषा उक्ति कस्याम् उपनिषदि वर्तते इति प्रश्नमस्ति एव। षष्ठप्रश्नः अस्ति, ये खलु जानन्ति अपि वक्तुम् अर्हन्ति। अत्र प्रश्न एतदपि भवति, एतत् पूर्णम् अपि ज्ञातव्यमेव। असतो मा सद्गमय तमसो मा ज्योतिर्गमय। कदाचित् एतदपि प्रश्नम् आगच्छति, असतो मा सद्गमय तमसो मा ज्योतिर्गमय, अथवा केवलं सामान्यरूपेण असतो मा सद्गमय एतत् कस्य ध्येयवाक्यमस्ति अपि कदाचित् प्रश्नः भवति एव। अस्तु, सामान्यरूपेण एतद् अस्माकं ज्ञातव्यम्। असतो मा सद्गमय एतद् वाक्यं कस्याम् उपनिषदि एव वर्तते एव। बृहदारण्यक, पुनश्च मुण्डकोपनिषद, ईशावास्योपनिषद, कठोपनिषद। अत्र पश्यन्तु भवन्तः, सर्वपुरातनं भवति ईशावास्योपनिषदि। एतत् खलु शुक्लयजुर्वेदेन सह सम्पर्कितः भवति। पुनः कठोपनिषद कृष्णयजुर्वेदेन सह सम्पर्कितः अस्ति। तदुपरान्तं मुण्डकोपनिषद अथर्ववेदेन सह, बृहदारण्यक शुक्लयजुर्वेदेन सह। यथा पूर्वमासीत् तथैव विकल्पाः सन्ति एव। असतो मा सद्गमय एतद् वाक्यं यदि पश्यामः वयं केन सह सम्बन्धितः भवति, अत्र समीचीनम् उत्तरं भवति बृहद् आरण्यक उपनिषद इति। सम्यक् उत्तरं भवति बृहद् आरण्यक उपनिषद इति। एतत् सर्वं नाम स्मरणे स्थापनीयमेव। कदाचित् प्रश्नः तथैव अपि आगच्छति एव। अतः केन्द्रीयमाध्यमिकशिक्षा बोर्ड् यत् अस्ति खलु, केन्द्रीयमाध्यमिकशिक्षा बोर्ड्, तस्य एव एषा उक्तिः भवति असतो मा सद्गमय इति। एतद् वाक्यमेव पुनश्च जवाहर् नवोदय विद्यालयस्य वाक्यं भवति प्रज्ञानं ब्रह्म इति। अतः एतत् सर्वमपि किञ्चित् स्मरणे स्थापनीयं। कदाचित् प्रश्नः भवितुम् अर्हति एव, असतो मा सद्गमय कस्याः संस्थायाः एव ध्येयवाक्यमस्ति। भवन्तः वक्तुम् अर्हन्ति एव अत्र सम्यक् उत्तरं केन्द्रीयमाध्यमिक शिक्षा बोर्ड यदस्ति किल, तस्य एव ध्येयवाक्यमस्ति इति। अग्रे परवर्ती प्रश्नं पश्यन्तु, उत्तिष्ठत जाग्रत प्राप्य वरान् निबोधयत् इति उक्ति कस्याम् उपनिषदि वर्तते? बहुवारमपि एतादृशः प्रश्नः आगच्छति एव मित्राणि। उत्तिष्ठत जाग्रत प्राप्य वरान् निबोधयत्, एषा उक्ति कस्याम् उपनिषदि वर्तते? स्थाने एतद् केन उक्तम् इति प्रश्नं करोति। एतद् उक्ति विवेकानन्दः वदति। विवेकानन्दः कुतः आनयति वाक्यमिदं? नाम उपनिषदतः एव वाक्यं स्वीकरोति। उत्तिष्ठत जाग्रत वरान् प्राप्य वरान् निबोधयत्, एतद् वाक्यम् उपनिषदतः एव सङ्ग्रहं करोति। कस्मात् उपनिषदात् इत्युक्ते कठोपनिषदात् एव। समीचीनम् अत्र उत्तरं भवति, कस्मात् उपनिषदात् एव नाम ग्रहणं करोति, कठोपनिषदात् एव। परवर्ती प्रश्नं प्रति गच्छामः एव। केन उपनिषदि कति अध्यायाः वर्तन्ते? केन उपनिषदि इत्युक्ते केन उपनिषदे कति अध्यायाः भवति? केन उपनिषदः कस्य वेदेन सह, केन वेदेन सह सम्बन्धितः अस्ति इत्यपि कदाचित् प्रश्नः अपि आगन्तुम् अर्हति एव। केन उपनिषदः केन वेदेन सह सम्पर्कितः भवति इति पश्यामः चेत् केन उपनिषदः सामवेदेन सह सम्पर्कितः भवति। सामवेदस्य नाम उपनिषद्द्वयं भवति। एकमस्ति केनोपनिषदः, अन्यम् एकं भवति छान्दोग्योपनिषदः। छान्दोग्योपनिषदः एवं प्रकारेण उपनिषद्द्वयमेव तत्र सामवेदे भवति। एकमस्ति केनोपनिषदः, अन्यम् एकं भवति छान्दोग्योपनिषदः। अत्र प्रश्नमस्ति, केन उपनिषदि कति अध्यायाः वर्तन्ते? समीचीनम् उत्तरं जानन्ति, वक्तुम् अर्हन्ति एव। केनोपनिषदः सामवेदस्य एव कश्चन अंशः अस्ति एव।
विकल्पाः सन्ति 3, 5, 4, 6 एवं प्रकारेण विकल्पाः सन्ति। पश्यामः चेत् समीचीनम् उत्तरम् अस्ति अत्र भवति 4 अध्यायाः सन्ति केनोपनिषदि। कति अध्यायाः वर्तन्ते? 4 अध्यायाः एव केनोपनिषदि वर्तते। परवर्ती प्रश्नः अस्ति अत्यन्तः सरलः प्रश्नः। यमनचिकेतासंवादः कस्याम् उपनिषदि वर्तते? बृहदारण्यकोपनिषद, मुण्डक उपनिषदि, ईशावास्योपनिषदि, कठोपनिषदि। पश्यामः चेत् अत्र समीचीनं विकल्पं भवति यमनचिकेतयोः नचिकेतयोः संवादः भवन्तः कठोपनिषदेव प्राप्तुम् अर्हन्ति। अत्यन्त महत्त्वपूर्ण नाम बहु उपादेय उपनिषद् भवति। अहं सम्पूर्णं पठितवान्। विकल्पानाम् अपि सज्जीकरणं कर्तुम् अर्हन्ति। बृहदारण्यक मण्डूकोपनिषद् भवति, क्षम्यतां मुण्डकोपनिषदि आगच्छति एव तत्र अथर्ववेदे, क्षम्यतां तद्वदेव एतत् सर्वं सामान्यरूपेण पुनश्च किञ्चित् स्मारयामि। पुनश्च कठोपनिषद् आगच्छति एव कृष्णयजुर्वेदे, एतदपि स्मरणे स्थापनीयं। कः केन वेदेन सह एव सम्पर्कितः भवति। तद्वदेव ईशावास्योपनिषद्, बृहदारण्यकोपनिषद्, तद् उपनिषद्द्वयं पुनश्च सम्बन्धितः भवति एव शुक्लयजुर्वेदेन सह इति। अस्तु, पुनश्च अग्रे पश्यामः एव। परवर्ती प्रश्नं प्रति गच्छामः। सत्यमेव जयते, अत्यन्तं महत्त्वपूर्णं प्रश्नमस्ति एव। सत्यमेव जयते, भवन्तः एतद् वाक्यं नैकत्रापि भवन्तः पश्यन्ति एव। सत्यमेव जयते इति उक्ति कस्याम् उपनिषदि वर्तते? बृहदारण्यकोपनिषद, मुण्डूक्योपनिषद, ईशावास्योपनिषदि, पुनश्च कठोपनिषद। एवं प्रकारेण 4 नाम अत्र विकल्पाः सन्ति। सम्यक् उत्तरं किं भवितुमर्हति भवन्तः वक्तुम् अर्हन्ति एव। सत्यमेव जयते, कदाचित् एतदपि प्रश्नमय भवति एव। सत्यमेव जयते कस्याः संस्थायाः किं भवति? ध्येयवाक्यं भवति। एतदपि कदाचित् प्रश्नः भवितुम् अर्हति एव। सत्यमेव जयते एतस्य अर्थं किमस्ति? सत्यस्य एव सर्वदा जयं भवति इति। पूर्वं यदि एकवारं वयं पश्यामः, सत्यमेव जयते नानृतं सत्येन पन्था विततो देवयानः, येन अकर्मम् अत्युषो ह्यः अपि कामो यत्र तत्सत्यस्य परमनिधानम्। यदि पश्यामः चेत् एतद् वाक्यम् अथवा सत्यमेव जयते एतद् उक्ति कस्याम् उपनिषदि वर्तते इत्युक्ते एषा उक्ति मुण्डूकोपनिषदि। यत्र भवन्तः द्रष्टुम् अर्हन्ति मुण्डूकोपनिषदि इत्युक्ते, क्षम्यताम् अत्र अह इति अभवत् एव ब्रह्मभाषा। प्रश्नमस्ति एव सत्यमेव जयते कस्याम् उक्तिः अस्ति इति। इत्युक्ते सत्यमेव जयते इति एषा उक्ति केन उपनिषदेन सह सम्पर्किता भवति इत्युक्ते सम्यक् उत्तरम् अत्र भवति एव। मुण्डूकोपनिषदेन सह एव तत् उक्ति अथवा एषा उक्ति संश्लिष्टा भवति इति। कदाचित् प्रश्नः एतदपि भवितुम् अर्हति एव। मुण्डूकोपनिषदः केन वेदेन सह सम्पर्कितः भवति इत्युक्ते अथर्ववेदेन सह एव अस्ति। अन्येषां तु विषये जानन्ति एव। कठोपनिषद् कृष्णयजुर्वेद, बृहत् पुनश्च ईशावास्योपनिषद् शुक्लयजुर्वेदेन सह सम्पर्कितः अस्ति इति। प्रश्न सत्यमेव जयते कस्य ध्येयवाक्यम् अस्ति इत्युक्ते भारतस्य यत् प्रतीकं भवति अशोकस्तम्भः, तत्र अधोभागे एव लिखितं भवति सत्यमेव जयते इति। अतः भारतस्य राष्ट्रीयवाक्यं ध्येयवाक्यं भवति सत्यमेव जयते। परवर्ती प्रश्नमस्ति बृहदारण्यक उपनिषदः केन वेदेन सह सम्बन्धितः भवति? बृहदारण्यक उपनिषदः केन वेदेन सह सम्पर्कितः अस्ति? ऋग्वेद, यजुर्वेद, सामवेद, अथर्ववेद। सामान्यरूपेण अवगच्छन्तु 10 प्रसिद्धाः उपनिषदाः सन्ति। ते च किल ते किं कुर्वन्ति? वेदेन सह वैदैः साकं सम्बन्धिताः भवन्ति। अत्र प्रश्नः अस्ति बृहदारण्यक उपनिषदः केन वेदेन सह सम्पर्कितः अस्ति? पश्यामः चेत् अत्र समीचीनम् उत्तरं भवति। बृहदारण्यक उपनिषदः एव शुक्लयजुर्वेदस्य कश्चन अंशः अस्ति। अतः शुक्लयजुर्वेदः भवति यजुर्वेदस्य भागः, अतः समीचीनम् उत्तरम् अस्ति अत्र यजुर्वेदः इति। ऋग्वेदस्य उपनिषदः भवन्ति ऐतरेय उपनिषदः, साङ्ख्यायन उपनिषदः। शुक्लयजुर्वेदस्य ईशोपनिषदः, बृहदारण्यकोपनिषदः। कृष्णयजुर्वेदस्य तैत्तिरीय, कठो, श्वेताश्वत, मैत्रेयिणी, महानारायणः। तद्वदेव सामवेदस्य छान्दोग्य, केनोपनिषदः। अथर्ववेदस्य प्रश्नोपनिषदि, मुण्डकोपनिषदि, माण्डूक्योपनिषदि। एवं प्रकारेण तत्र विभाजिताः सन्ति एव। परवर्ती प्रश्नः अस्ति केन उपनिषदः केन सह सम्पर्कितः अस्ति इति। केन उपनिषदः केन वेदेन सह सम्पर्कितः अस्ति इति तत् प्रश्नं करोति एव। समीचीनम् उत्तरं ये जानन्ति वक्तुम् अर्हन्ति एव। केन उपनिषदः केन सह सम्पर्कितः अस्ति इति।
ऋग्वेदः यजुर्वेदः पुनश्च ऋग्वेद यजुर्वेदः सामवेदः अथर्ववेदः पश्यामः चेत् समीचीनम् उत्तरमस्ति सामवेदेन सह सम्पर्किता अस्ति इति। द्वासुपन्ना संयुजा इति युक्ति कस्यम् उपनिषदि वर्तते? बृहदारण्यक, मुण्डकोपनिषद, ईशावास्योपनिषद, कठोपनिषद एवं प्रकारेण चत्वारः विकल्पाः सन्ति। द्वासुपन्ना सुजा इति युक्ति कस्यम् उपनिषदि वर्तते? पश्यामः चेत् तत्र समीचीनम् उत्तरं भवति मुण्डकोपनिषदे इति। मुण्डकोपनिषदे एषा उक्तिः एव वर्तते एव। परवर्ती प्रश्नं पश्यामः। यजुर्वेदस्य उपनिषद न वर्तते। यजुर्वेदस्य भागद्वयं भवति, एकं भवति कृष्णयजुर्वेदः, अन्यम् एकं भवति शुक्लयजुर्वेदः इति। अत्र यजुर्वेदस्य किं भागं न भवति? कृष्णयजुर्वेदस्य पश्यामः चेत् क्षम्यतां शुक्लयजुर्वेदस्य बृहदारण्यकोपनिषद, ईशावास्योपनिषद, कठोपनिषद कृष्णयजुर्वेदस्य एव भागः भवति। अत्र प्रश्नमस्ति, इदानीं तु भवन्तः उत्तरमपि ज्ञातवन्तः इति चिन्तयामि एव। बृहदारण्यक उपनिषद कस्य वेदस्य अस्ति इति तु ज्ञातवन्तः एव। पुनश्च ईशावास्योपनिषदपि कस्य वेदस्य भागः भवति इत्युक्ते शुक्लयजुर्वेदस्य, कृष्णयजुर्वेदस्य कठोपनिषद। तर्हि अवशिष्टं भवति प्रश्नोत्तरोपनिषद इति, एतद् भवति एव अथर्ववेदस्य एव अथर्ववेदस्य एव अंशः। अतः समीचीनम् उत्तरमत्र प्रश्नोत्तर उपनिषदि इति भवति एव, प्रश्नोपनिषदि क्षम्यताम्। कठोपनिषदे कतिभिः बह्वीः विभक्ताः सन्ति? कठोपनिषदः कतिभिः बह्वीः विभक्ताः? समीचीनम् उत्तरं ये जानन्ति वक्तुम् अर्हन्ति एव। कठोपनिषदः कतिभिः बह्वीः विभक्ता? समीचीनम् उत्तरं षड्बह्वीभिः इति। परवर्ती प्रश्नमस्ति, सर्वं खलु इदं ब्रह्मम् इति उक्तिः कस्यम् उपनिषदि वर्तते? सर्वं खलु इदं ब्रह्म एतद् उक्तिः कस्यम् उपनिषदि वर्तते? चत्वारः विकल्पाः सन्ति एव। पश्यामः चेत् छान्दोग्योपनिषदः, माण्डूक्योपनिषदः, पुनश्च ईशावास्योपनिषदः, ऐतरेयोपनिषदः एवं प्रकारेण चत्वारः विकल्पाः सन्ति एव। अत्र प्रश्नमस्ति, सर्वं खलु धर्मसाधनं, क्षम्यतां, सर्वं खलु इदं ब्रह्मम् एषा उक्तिः कस्य अस्ति इति प्रश्नं करोति। प्रश्नोपि कदाचित् एवमपि भवितुम् अर्हति, सर्वं खल्वीदं, क्षम्यतां, खलु इदम् एव आगच्छति मुखात् एव। सर्वं खल्वीदं ब्रह्म एषा उक्ति कस्य संस्थायाः ध्येयवाक्यम् इत्यपि कदाचित् प्रश्नः भवितुम् अर्हति एव। अस्तु, ततः पूर्वमेव पश्यन्तु एव छान्दोग्योपनिषदात् एव एतद् उक्ति आगच्छति एव। पश्यामः चेत् छान्दोग्योपनिषदे एव एषा उक्ति महावाक्यं भवति। एतत् सर्वमेव अहं ब्रह्मास्मि विषये चर्चयामः चेत् यजुर्वेदे भवति। तत्त्वमसि एतत् पश्यामः चेत् छान्दोग्योपनिषदे अस्ति। अयम् आत्मा ब्रह्म एव माण्डूक्योपनिषदे, प्रज्ञानं ब्रह्म ऐतरेयोपनिषदे। प्रज्ञानं ब्रह्म तु जानन्ति एव, एतद् वाक्यं भवति नवोदय विद्यालयेषु एव। अत्र प्रश्नमस्ति एव, सर्वं खल्वीदं ब्रह्मम् एतत् कस्य उपनिषदस्य एव अंशः अस्ति इति छान्दोग्योपनिषद एव। अग्रे पश्यामः, परवर्ती प्रश्नं प्रति गच्छामः। ईशावास्योपनिषदि कति मन्त्राः सन्ति? ईशावास्योपनिषदि कति मन्त्राः सन्ति इति एतत् प्रश्नं करोति एव। पश्यामः चेत् अत्र समीचीनं उत्तरं भवति 18 मन्त्राः सन्ति एव। प्रज्ञानं ब्रह्म इति उक्तिः कस्याम् उपनिषदि वर्तते? प्रज्ञानं ब्रह्म एषा उक्तिः कस्याम् उपनिषदि वर्तते इति अत्र प्रश्नं करोति एव। प्रज्ञानं ब्रह्म एषा उक्तिः कस्याम् उपनिषदि अस्ति इति प्रश्नम् अत्र अस्ति। छान्दोग्योपनिषद, मुण्डकोपनिषद, ईशावास्योपनिषद, ऐतरेयोपनिषद। पश्यामः चेत् समीचीनम् उत्तरं भवति एव अत्र ईशावास्योपनिषदि इति। प्रज्ञानं ब्रह्म कस्याः संस्थायाः ध्येयवाक्यम् इत्युक्ते जवाहरलाल् नवोदय विद्यालयेषु एव ध्येयवाक्यं भवति। परवर्ती प्रश्नः अस्ति, माण्डूक्योपनिषद् कतिषु खण्डेषु विभक्ताः? माण्डूक्योपनिषद् कतिषु खण्डेषु विभक्ता अस्ति? समीचीनम् उत्तरं 12 खण्डेषु विभक्ताः इति। परवर्ती प्रश्नः अस्ति, प्रश्नोपनिषदानुसारं पिप्पलादि ऋषे शिष्यः नास्ति। प्रश्नोपनिषदानुसारं पिप्पलादि ऋषे शिष्यः एतेषु कः नास्ति? अत्र सम्यक् उत्तरं भवति आरुणिः इति। आरुणि किं भवति? पिप्पलादेः शिष्यः न भवति एव। परवर्ती प्रश्नं प्रति गच्छामः। तत्त्वमसि इति उक्तिः कस्याम् उपनिषदि वर्तते? एतस्मिन् विषये अहं पूर्वमेव उक्तवान्। तत्त्वमसि इत्युक्ते अर्थं भवति त्वमेव ब्रह्मा इति। तत्त्वमसि एतत् कस्याम् उपनिषदि वर्तते?
पश्यामः चेत् समीचीनम् उत्तरं छान्दोग्योपनिषदे इति एव। छान्दोग्योपनिषदे एव तत् तत्त्वमसि एतद् वाक्यमेव अस्ति। परवर्ती प्रश्नः अस्ति मुण्डकोपनिषदि कति मुण्डकानि सन्ति इति। मुण्डकोपनिषदि कति मुण्डकानि सन्ति? पश्यामः चेत् तत्र समीचीनम् उत्तरं त्रीणि मुण्डकानि सन्ति इति एव अत्र समीचीनम् उत्तरं भवति एव। परवर्ती प्रश्नं वरुणभृगुसंवादः कस्याम् उपनिषदि वर्तते? वरुणभृगुसंवादः कस्याम् उपनिषदि वर्तते? छान्दोग्योपनिषद, मुण्डकोपनिषदि, ईशावास्योपनिषदि, तैत्तिरीयोपनिषदि। पश्यामः चेत् समीचीन उत्तरं भवति एव तैत्तिरीयोपनिषदि। परवर्ती प्रश्नः अस्ति अहं ब्रह्मास्मि, अत्यन्तं महत्त्वपूर्णवाक्यं भवति, बहुवारं परीक्षासु एव आगच्छति। अहं ब्रह्मास्मि एतद् वाक्यम् इति उक्तिः कस्याम् उपनिषदि वर्तते? अत्र बृहदारण्यक उपनिषदि इति अत्र उल्लिखितः अस्ति। सम्यक् उत्तरं भवति अहं ब्रह्मास्मि। बृहदारण्यक नाम उपनिषदेव अस्ति एव। पश्यामः चेत् एतदपि कदाचित् प्रश्नः अपि आगच्छति अहं ब्रह्मास्मि एतस्य अर्थं किम् अस्ति? अहम् एव ब्रह्म इति भगवान् स्वयं वदति, तस्य अर्थमेव भवति एव। मित्राणि एतदेव अद्यतनसत्रमासीत् यत्र वयं चर्चितवन्तः उपनिषदस्य सारविषये, पुनश्च केचन परीक्षा उपयोगी प्रश्नानां सम्पर्के। निश्चयेन एतस्मात् सन्दर्भात् प्रश्नद्वयमेव उपनिषदभागात् भविष्यति। मिलामः अग्रिमसत्रे मित्राणि, तावत्पर्यन्तं विरमामि। जयतु भारतं, वन्दे संस्कृतं, वन्दे मातरम्। धन्यवाद मित्राणि, नमस्कारः।